out of 42 विद्यालयद्वयं प्राप्तम्। अन्य विद्यालयद्वयस्य फलकम् एक आपणे, सामान्य किराणा आपणः भवति किल, तत्र स्थापितमासीत्। एकस्य विद्यालयस्य फलकम् एकत्र ग्रामे वृक्षे स्थापितमासीत्, बाणचिह्नमासीत्, परन्तु कुत्रापि तत् न प्राप्तम्। एवं पञ्चानां स्थितिः 42 मध्ये। अन्य 37 विद्यालयाः न प्राप्ताः एव, केवलं कागदे अस्ति, ग्रांट निमित्तं, वेतन निमित्तं, नकल एतत् कृत्वा पास सर्टिफिकेट डिस्ट्रीब्यूशन निमित्तं। सो समग्र भारतदेशे संस्कृतशिक्षणस्य पारंपरिकशिक्षायाः स्थितिः, ततः तस्य परिणामः अत्र अस्माकं स्कूल शिक्षायां, पारंपरिकशिक्षायामपि विद्यालयीयस्तर। अतः ते एव शिक्षकाः अत्र, ते किं संस्कृतं पाठयन्ति, पाठयितुमपि न शक्नुवन्ति। तर्हि इतोपि बहवः विषयाः सन्ति, अहं कतिचन उक्तवान्, अत्र तं विषयं त्यजामि। छात्राः अपि यथा गुणवत्तायां पाठनपद्धति, तत्र 5-6 विषयाः सन्ति किल, पाठनपद्धतेः पाठ्यपुस्तकस्य अहं किञ्चित् वर्णनं कृतवान्, मध्यप्रदेशस्य कथं, बिहारस्य कथं तत् हानिकारकमस्ति, पाठनपद्धतिविषये उक्तवान्, छात्राणां विषये उक्तवान्, छात्राः कीदृशाः आगच्छन्ति, अतः ते अपि सीरियस् न, स्कोर् अङ्काः प्राप्तव्य इत्यादि। शिक्षकाः अपि एतादृशाः एव स्तररहिताः। पुनः व्यवस्था अपि तथैव, शिक्षकप्रशिक्षणम् इति या व्यवस्था अस्ति सर्वत्र राज्येषु, SCRT इति सेकेण्डरी एजुकेशन् टीचर् ट्रैनिङ्ग् व्यवस्था अस्ति। गणित विज्ञान इतिहासादि अन्य विषय शिक्षकाणाम् इन सर्विस ट्रेनिंग भवति SCRT मध्ये, डाइट मध्ये, परन्तु संस्कृत शिक्षकाणां ट्रेनिंग न भवति अद्यपर्यन्तं, न बहुधा न जातम्। एवं एतत् सर्वं परीक्षा पद्धतिः अपि तथैव अस्ति। परीक्षायामपि यावत्पर्यन्तं परीक्षा पद्धतिं न परिवर्तयति, मूल्याङ्कन पद्धतिः न भवति। एतत् सर्वं यद्यपि एवं स्थितिः अस्ति, तथापि संस्कृतभारत्याः प्रयत्नेन CBSE विद्यालयेषु इदानीं कम्युनिकेटिव् अप्रोच् इति आरम्भः अभवत्, 10 वर्षतः प्रचलति। तदर्थं देशे सर्वत्र शिक्षकप्रशिक्षणस्य आरम्भः भवतु, तत्र किञ्चित् परिवर्तनम् आगतमस्ति। गुजरात् राज्ये 6 कक्षातः पूर्वम् 8तः आसीत्, इदानीं 6तः आरम्भः अभवत्। तत्र संस्कृतमाध्यमेन पाठनीयम् इति प्रयत्नः आरब्धः, तत् प्रचलति। केरल, कर्णाटक एवं केषुचित् राज्येषु संस्कृतमाध्यमेन संस्कृतपाठनस्य प्रारम्भः अभवत्। संस्कृतभारती कार्यकर्तारः एव स्थाने स्थाने गत्वा शिक्षकप्रशिक्षणकार्यक्रमं कुर्वन्तः सन्ति। केरले संस्कृतशिक्षकसङ्घे संस्कृतभारती कार्यकर्तारः प्रविष्टवन्तः, तत्र परिवर्तनम् आनीतवन्तः। एवं बहुषु राज्येषु इदानीं नूतनतया संस्कृतशिक्षणे गुणवत्ता आनेतव्या इति विशेषप्रयत्नाः प्रचलन्ति। तदर्थं पाठनपद्धतिपरिवर्तनं, नूतनपाठ्यपुस्तकानां निर्माणं, सरल आकर्षकपाठ्यपुस्तकानां निर्माणं, शिक्षकाणां प्रशिक्षणं गवर्नमेंट न करोति, वयं कुर्मः। संस्कृतभारतीद्वारा इदानीं तत्र तत्र राज्ये राज्ये स्थाने स्थाने शिक्षकप्रशिक्षणशिबिरं भवति। क्वचित् अस्माकं यदि योग्यकारिणः सर्वे पृष्ठाः अङ्गीकृतवन्तः, तदनुसारं टेक्स्ट बुक बोर्ड द्वारा नूतन टेक्स्ट बुक निर्माणम् अपि कृतं, परन्तु शिक्षकप्रशिक्षणं कृत्वा अनन्तरं टेक्स्ट बुक इम्प्लिमेण्टेशन् करणीयमासीत्, नो चेत् शिक्षकस्य सामर्थ्यं न भवति। तत्र दोषाः अभवत्, गडबड कृतवन्तः, त्वरां कृतवन्तः, अनुक्त्वा अस्मान् अनुक्त्वा टेक्स्ट बुक एकदम इंट्रोड्यूस् कृतवन्तः। सर्वत्र राजस्थाने शिक्षकाः विरोधं कृतवन्तः, ओ एतत् कष्टं भवति, रिजेक्ट् अभवत्। पुनः इदानीं प्रोसेस् आरम्भः करणीयश्चेत् इतोपि कति वर्षाणि आवश्यकानि। सो एवं क्वचित् क्रियान्वयने दोषः भवति चेत् सेट्बैक् अपि भवति। परन्तु अस्माकं रोड ब्लॉक इति मार्गावरोधः शिक्षकाणां मानसिकता, शिक्षकाणां संस्कृतस्य विरोधः समाजतः न, अस्माकमेव आन्तरिकविरोधः। गुणवत्ता इदानीं यदि संस्कृतस्य ह्रासे कारणानि कानि इति पृच्छति चेत् समाजस्य कारणानि भवितुमर्हति, सर्वकारस्य कारणानि भवितुमर्हति, परन्तु ततोपि अधिकम् अस्माकं निष्क्रियता, सज्जनसक्रियता, सज्जननिष्क्रियता इति द्वयम् अस्ति। दुर्जनसक्रियता, दुर्जननिष्क्रियता।
दुर्जनानां सक्रियता कारणेन एवं सर्वत्र अन्यायम् अत्याचारः प्रचलति इति वयं वदामः। दुर्जनसक्रियता कारणेन न, सज्जननिष्क्रियता कारणेन एतत् सर्वं प्रचलति। अतः अन्धकारः इति किमपि न भवति, प्रकाशस्य अभावः एव अन्धकारः। तथैव अन्धकारसदृशं दुर्जनसक्रियता, सज्जनसक्रियता एव प्रकाशसदृशं। सज्जनसक्रियता भवति चेत् दुर्जनः अवश्यं निष्क्रियाः भवन्ति। संस्कृतक्षेत्रे अस्माकम् इनिशियेटिव् नासीत्। वयं यदा इदानीं मध्यप्रदेशे उदाहरणार्थं वदामि, मध्यप्रदेशे षष्ठकक्षातः दशमकक्षापर्यन्तं संस्कृतपाठस्य प्रावधानम् अस्ति। षष्ठतः दशमपर्यन्तं बै डिफाल्ट्, नाम तृतीयभाषा अन्यभाषा तथा नास्ति इति कारणेन 95% छात्राः संस्कृतं पठन्ति षष्ठकक्षातः। परन्तु षष्ठ सप्तम अष्टमकक्षासु अत्यधिकछात्राः पठन्ति। इतिहासे अद्यपर्यन्तं मध्यप्रदेशे षष्ठ सप्तम अष्टमकक्षासु संस्कृत टीचर पोस्ट कदापि न दत्तं। गणितशिक्षकः, विज्ञानशिक्षकः, हिन्दीशिक्षकः संस्कृतं पाठयति। 9th 10th मध्ये सेकेंडरी स्कूल्स मध्ये 28,000 स्कूल्स मध्ये संस्कृतपाठः भवति। 9th 10th मध्ये 28,600 स्कूल्स। टोटल संस्कृत टीचर पोस्ट 9th 10th मध्ये कति दत्तानि? 4,800 टीचर्स। तत्रापि इदानीं 4,000 टीचर्स कॉन्ट्रैक्ट बेसिस मध्ये सन्ति, केवलम् 800 टीचर्स संस्कृत टीचर्स सन्ति। कथम् एतद् भवेत्? पाठन गुणवत्ता, शिक्षकाः एव न सन्ति, गणित विज्ञान इत्यादि पाठयति चेत् किं भवितुम् अर्हति? अतः परिणामतः वयमपि बहु प्रयत्नं कृत्वा तत्र गत्वा एतत् कुर्मः। एतद् लाबियिङ्ग् इति आङ्ग्लभाषायां वदति, अथवा पालिसी पर्सुयेशन् इति वदतु, अनुवर्तनं बहु प्रयत्नं कुर्मः। परन्तु जनानां भिन्नभिन्नकारणेन भिन्नभिन्न समस्या। हा, एतदर्थम् अहम् एतद् उक्तवान्, संस्कृतज्ञानम् अस्माकं दृष्टिः, अस्माकम् अनवगमनम्, अस्माकं निष्क्रियता मध्यप्रदेशे टिल् 2003 कदापि संस्कृतज्ञैः डिमाण्ड् न कृतं संस्कृत टीचर पोस्ट ददातु इति। इतिहासे वयमेव कदापि डिमाण्ड् न कृतवन्तः, आन्दोलनं न कृतवन्तः। गवर्नमेंट अन्ये किमर्थं कुर्वन्ति? वयं यदि प्रार्थयामः खलु। 2003 मध्ये किम् अभवत्? तदा मुख्यमंत्री समीपे वयम् एक डेलिगेशन रूपेण पूर्वमेव प्लान्ड् आसीत्। प्रातः 10 वादने मेलनम् इति आसीत्। तत्र डिमाण्ड् स्वीकृत्य गतवन्तः। तस्मिन् दिने प्रातः तत्र एक गुफामन्दिरमिति अस्ति, तत्र एक महन्तः अस्ति संस्कृतज्ञः। मुख्यमंत्री तस्य मन्दिरस्य भक्तः, प्रति सोमवासरं गच्छति। तद्दिने तत्र गतवान्। महंत जी मिलितवान्, बैठिए बैठिए, नहीं नहीं मुझे अभी जाना है, संस्कृत का मीटिंग है। क्या? नहीं, वो संस्कृत भारती कुछ लोग आ रहे हैं, आगच्छन्तः सन्ति। सः महंत उक्तवान्, तो आप एक संस्कृत विश्वविद्यालय शुरू करिए। मीटिंग मध्ये 5 IAS ऑफिसर्स, ऑल फाइनेंस सेक्रेटरी, एजुकेशन सेक्रेटरी, सर्वविध वयं बहु एकमासं होमवर्क कृतवन्तः। समग्र प्रान्तस्य स्टडी, किं किं करणीयं, कुत्र कुत्र किं करणीयं, सर्वं प्लान् रेडी आसीत्। 5 कैबिनेट मिनिस्टर्स अपि आसन्। सर्वं श्रुत्वा मुख्यमंत्री किं कृतवान्? हम एक संस्कृत विश्वविद्यालय स्थापित करेंगे। एतत् सर्वं पुनः वयं तत्रैव बहु प्रयत्नं कृतवान्। अन्ते उक्तवान्, ओके 700 टीचर पोस्ट्स आर् सैंक्शन्ड इति। परन्तु तत् 700 टीचर पोस्ट अन्ते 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 तद् 330 पर्यन्तम् आगतं। यदा फाइल अद्य पर्यन्तम् एकमपि पोस्ट पूर्णं नास्ति। इदानीं भर्ती प्रक्रिया प्रचलति। कल्पनां करोतु, कति वर्षाणि? 10 वर्षाणि अभवन्। अपि च विश्वविद्यालयः, संस्कृत विश्वविद्यालयः स्थापितः, बेस् नास्ति। विश्वविद्यालयं प्रति छात्राः कुतः आगच्छन्ति? मध्यप्रदेशस्य एक संस्कृत भारती तत्र शेडा किमपि एकं जिल्ला केन्द्र, रीवा जिल्ला केन्द्रतः एकः संस्कृत भारती कार्यकर्ता मह्यं गतवर्षे पत्रं लिखति। सः जिल्ला संयोजकः, युवा, आचार्यपर्यन्तं पठितवान्। तस्य पत्रे
कार्यस्य किमपि संस्कृतभारती कार्यस्य तस्मिन् जिल्ला मध्ये का प्रगतिः इत्यादि का व्यवस्था इत्यादि तद्विषये पत्रं लिखितवान्। तत्र परन्तु अन्य अंशमपि सः लिखितवान् दुःखेन, यत् 10 वर्षपूर्वं यदा अहम् एतस्मिन् संस्कृतविद्यालये आचार्यकक्षायां पठामि स्म तदा तस्मिन् संस्कृतमहाविद्यालये 200 छात्राः आसन्, परन्तु इदानीं 10 वर्षानन्तरं केवलं 14 छात्राः सन्ति। संख्याह्रासविषये सः दुःखं प्रकटयति। संस्कृतविद्यालयः रिक्तः दृश्यते, सर्वत्र ऊर्णनाभजालाः सन्ति, सर्वं वर्णयति। अन्ते अपरमपि एकं सः लिखितवान्, अहम् इदानीम् एक प्रैवेट् स्कूल् मध्ये पाठयामि, मम वेतनं 1500 रूप्यकाणि 1500, परन्तु अहं बहिः सर्वत्र 3500 इति वदामि, यतः मम विवाहः नाभवत्। यदि अहं सत्यं वदामि मम कन्या न लभ्येत। एषा संस्कृतशिक्षकाः अद्य कथं जीवन्तः सन्ति इति मध्यप्रदेशे अहमेव पश्यन् अस्मि। कदापि अपॉइंटमेंट न अभवत् इति कारणतः 15 वर्षेभ्यः येषां कार्यकर्तॄणाम् अहं पद्मकुमार वयं सर्वे कार्यकर्तॄणां प्रशिक्षणं कुर्मः, यान् वयं महोदयः अत्र स्वयम् अत्र साक्षी, अस्माकं 10 दिनानाम् आवासीय प्रशिक्षणशिबिरं भवति। कुरुक्षेत्र से शास्त्री और राष्ट्रीय संस्कृत संस्थान से सर्वदर्शन से आचार्य। जॉब नहीं मिली तो पृष्ठ बन न प्राप्तम्। अपि च एषः अपि अस्माकं सर मैं पढ़ते टाइम एक साल में 6 सील्ड संस्कृत भाषण में लाया हूं अपने कॉलेज जी। सो 10 दिनानाम् आवासीय प्रशिक्षण शिबिरे एषः अपि भागं स्वीकृतवान्। अद्य पर्यन्तं लक्षाधिकछात्राणाम् एतादृशानां वयं 10 डे टीचर ट्रेनिंग प्रोग्राम मध्ये तद् प्रशिक्षणं दत्तवन्तः। ते सर्वे अपि अस्माकं सम्मुखे, अहं पश्यन् अस्मि 32 इयर्स् तः, रात्रौ मम निद्रा नागच्छति बहुधा। किमर्थम्? अस्माकं ये युवानः, अहं पश्यन्नेव अस्मि, ते सर्वे रोजगार नास्ति। कोऽपि केटरिंग सर्विस मध्ये तत्र केटरर रूपेण कार्यं करोति, सेक्यूरिटी गार्ड रूपेण, न्यायशास्त्रम् अधीतवान्, सेक्यूरिटी गार्ड रूपेण कार्यं करोति। कश्चन उत्तरप्रदेशे रिक्षा चालनमपि कुर्वन्ति। एवं भिन्न भिन्न कुत्रापि कान्स्टेबल्स् जाताः। एषा स्थितिः संस्कृतक्षेत्रस्य। अस्माकं सम्मुखे एतत् सर्वं जायमानम् अस्ति। वयं संघर्षं कुर्वन्तः स्मः, प्रयत्नं कुर्वन्तः स्मः। एतत् सर्वं सति चेत्, एतत् सर्वे सति चेदपि मम दुःखम् एतदर्थं भवति यत् संस्कृतशिक्षकाः, संस्कृतविद्वांसः, संस्कृतप्राध्यापकाः, विश्वविद्यालयेषु ये प्रोफेसर्स् सन्ति, तेषाम् एतद्विषये कन्सर्न् नास्ति। अन्यथा मा चिन्तयतु। तेषु आक्षेपं न कुर्वन् अस्मि। अस्माकं संस्कृतजगत् यावत् पर्यन्तं मम टेन्यूर् पोस्ट् भवति तावत् पर्यन्तम् एकवारं मम टेन्यूर् स्थिरं जातं, नाम मम पदं स्थिरं जातं, बस् अनन्तरं मम एतत् नास्ति। प्रयारिटी इदानीम् एकं तु तदर्थं सङ्घर्षः करणीयः, नो चेत् कः एतत् करोति? न करोति। अतः संस्कृतज्ञाः यथा सन्ति तथा समाजः अस्ति। वयं तदर्थं तस्य संस्कृतस्य रक्षणार्थम् एतत् न कृतवन्तः। अस्तु, सर्वकाराधीनम् एतत् सर्वं, पोस्ट् दानं सर्वकाराधीनं, पाठनं भवदाधीनं। भवान् आकर्षकरूपेण परिश्रमं कृत्वा संस्कृतमाध्यमेन पाठयतु। पुस्तकनिर्माणं भवदधीनं, भवान् एतत् करोतु। न्यूनातिन्यूनं गवर्नमेंट इदानीं सेंट्रल संस्कृत बोर्ड मीटिंग भवति वर्षे 2 वारं, तत्र शिक्षामन्त्री उपस्थितः भवति। तत्र विषयम् आनयतु, सब्जेक्ट रैस् करोतु, तद्वा करणीयं किल। लीडरशिप किमस्ति? सर्वत्र कमिटीस्। इदानीं भारते धाराद्वयमस्ति, एकं ट्रेडिशनल धारा, एकं यूनिवर्सिटी द्वारा। यूनिवर्सिटी धारा इत्युक्ते BA MA इत्यादि इत्यादि, अपरम् एतद्धारा। पारंपरिकधारायां ये पठितवन्तः, शास्त्री आचार्य इत्यादि पठितवन्तः, ते कदापि यूनिवर्सिटीस् मध्ये स्वीकृताः न भवन्ति। ते सर्वे स्कूल्स् मध्ये टीचर रूपेण गच्छन्ति। अतः समस्या द्वयम्। अत्र ये आङ्ग्लमाध्यमेन पठितवन्तः ते सर्वे यूनिवर्सिटीस् मध्ये, कॉलेजेस् मध्ये स्थान मान प्रतिष्ठा धनं सर्वम् आङ्ग्लमाध्यमेन पठितवताम् अभवत्।
पारंपरिकमाध्यमेन शास्त्राध्ययनं कृतवन्तः तेषां प्रैमरी स्कूल टीचर वेतनं पाठयति सेकेंडरी स्कूल मध्ये तदपि प्रैमरी टीचर वेतनम् अपि च अहं यदि न्यायबोधिनी ग्रन्थम् अधीतवान् व्याकरण महाभाष्यम् अधीतवान् अहम् अत्र अष्टमकक्षायाम् अत्र तत्र इति पाठं करोमि मम शास्त्रज्ञानं कुत्र विस्मरणं भवति सर्वेषां विदुषां ज्ञानं परिसमाप्तम् अभवत् तो एतादृश एतस्य सर्वस्य परिवर्तनम् एजुकेशन मिनिस्टर एतत् किं जानाति सः किमपि एतद् विषये न जानाति एतद् संस्कृतज्ञ अस्माभिः कोर्स करेक्शन करणीयं न ब्यूरोक्रेट्स न IAS अधिकारी न शिक्षा मंत्री ते एतद् भेदं न जानन्ति संस्कृतज्ञानम् अस्मा संस्कृत लीडरशिप हैज फेल्ड in rightly diagnosing the disease taking the course correction right किं करणीयम् इदानीम् उदाहरणार्थं 3 वर्षपूर्वं 20 वर्षपूर्वं go back to 80s there were only 3 संस्कृत universities संपूर्णानंद संस्कृत विश्वविद्यालय कामेश्वर सिंह दर्भांग संस्कृत विश्वविद्यालयः then 79 मध्ये जगन्नाथ संस्कृत विश्वविद्यालय ओरिस्सा मध्ये स्थापना अभवत् 3 एव परन्तु इदानीं 15 संस्कृत विश्वविद्यालयाः सन्ति 12 अधिक विश्वविद्यालयानां स्थापनम् अभवत् कथं संस्कृतज्ञानम् अस्माकमेव डिमाण्ड् सर्वे संस्कृत प्राध्यापकाः एव डिमाण्ड् कृतवन्तः राज्ये राज्ये इदानीं 16 विश्वविद्यालये छत्तीसगढ़ मध्ये स्थापना प्रचलति डिमाण्ड् केषां संस्कृत अध्यापकानामेव किमर्थं संस्कृत विश्वविद्यालये भवेत् किमर्थं लेक्चरर रीडर भवति रीडर प्रोफेसर भवति प्रोफेसर VC भवति बस दैट इज ऑल संस्कृत क्षेत्रे इदानीं 20 इयर्स पूर्वम् इदानीं 20 इयर्स अनन्तरं 30 इयर्स अभवन् इदानीं किं क्वालिटेटिव् चेंज अभवत् 14 संस्कृत विश्वविद्यालयानाम् आगमनानन्तरं क्वालिटेटिव् चेंज किम् अभवत् किमपि न अभवत् तथैव लाल बहादुर शास्त्री विद्यापीठं पूर्वमपि तथैव आसीत् इदानीमपि तथैव अस्ति तिरुपति बिल्डिंग्स अधिकम् अभवत् दैट इज ऑल पॉलिटिशियंस कृते आई हैव गिवन फॉर संस्कृत आई हैव गिवन यू यूनिवर्सिटी द एंटायर बजेट ब्लड सर्वं सकिंग अभवत् बिल्डिंग कृते टीचिंग क्वालिटी इंप्रूवमेंट कृते टीचर ट्रेनिंग कृते अस्माकं प्रायोरिटी एरिया किं तत् वयं न अवगतवन्तः न स्कूल एजुकेशन अवगतवन्तः न टीचर तद् अवगतवन्तः न रीडिंग राइटिंग एतद् नास्ति बहु किमपि कर्तुं शक्यते भाषा शिक्षणे कतिविध रिसर्च करणीयमस्ति संस्कृत शिक्षणे अपि एडल्ट बिगिनर्स कृते कथं करणीयं भिन्न भिन्न कोर्स मॉड्यूल्स कथं डेवलप करणीयं पाठनं कथं करणीयं बहुविध विषयाः सन्ति तद्विषये तन्न अभवत् सो संस्कृत विदुषां संस्कृत शिक्षकाणां अस्माकं जनाः ये सन्ति तेषां दृष्टिः विजन् अथवा एतत् प्लान् कदापि इदानीं संस्कृत क्षेत्रे विजन् 2020 अथवा नेक्स्ट 10-20 इयर्स प्लान् किं कदापि चर्चा न अभवत् एतद् विषये प्रपोजल इत्यादि सो करणीय मुख्यतया संस्कृतज्ञानम् अस्माकं कारणेनैव एतादृश स्थितिः आगता सौभाग्येन बहवः अद्यत्वे नूतन चिन्तनं कुर्वन्तः सन्ति नूतन यथा इदानीं वर्ल्ड संस्कृत कान्फरेन्स् अस्ति अद्य पर्यन्तं गत कान्फरेन्स् पर्यन्तं कदापि संस्कृत पेडगाजी नासीत् एतद्वारम् एट्लीस्ट् पैनल सेशन आरम्भः अभवत् गुड बिगिनिंग सो एवं बहुत्र इदानीं परिवर्तनम् आगच्छत् अस्ति युवानः संस्कृतशिक्षकाः बहवः अद्य संस्कृतपाठने नानाविध प्रयोगान् कुर्वन्तः सन्ति संस्कृत प्रमोशन फाउंडेशन द्वारा अपि वयम् इदानीं 2-3 संस्कृत वाइस चान्सलर्स वर्कशॉप संस्कृत वाइस चान्सलर्स सर्वे एकत्र न आगच्छन्ति स्म अस्माभिः प्रथमवारम् इदानीं 2-3 टाइम्स अस्माभिः तेषाम् एकत्रीकरणं कृतं मिलित्वा कार्यं करणीयम् इति वर्ल्ड संस्कृत बुक फेयर इदानीं संस्कृत साहित्योत्सव इत्यादि एतत् कृतं पुनः ते अपि इदानीं तदा तदा मेलनस्य आरम्भं कृतवन्तः किञ्चित् कलेक्टिव् चिन्तनस्य प्रारम्भः जातः अस्ति परन्तु अस्माभिः गन्तव्यं बहुदूरम् अस्ति बहुविध शिक्षणसामग्री निर्माणं करणीयं शिक्षकाः आहत्य 5 लाख संस्कृतशिक्षकाः सन्ति ते सर्वे संस्कृतेन वक्तुं समर्थाः न
ते सर्वे सर्टिफिकेट होल्डर्स तावदेव समाजस्य संस्कृतपाठात् पूर्वं संस्कृतशिक्षकाणां पाठः करणीयः अस्ति 5 लाख संस्कृतशिक्षकाणां प्रशिक्षणं करणीयमस्ति बहुविध कार्याणि करणीयानि सन्ति सौभाग्येन एतादृशचिन्तकाः बहवः सन्ति तत्र अहम् उत्तममेव भवेत् इति आशास्महे बहुकालं स्वीकृतवान् बहुशः घण्टाधिकं कालं विषयम् उपस्थापितवान् यदि द्वित्राः प्रश्नाः सन्ति चेत् केचन प्रश्नाः सन्ति चेत् किञ्चित् पृच्छतु वयं किं कर्तुं शक्नुमः अत्र स्थित्वा वयं यत्र स्मः तत्र संस्कृतमाध्यमेन पाठनस्य प्रयोगान् कुर्मः एकः विषयः द्वितीयं भवतामपि परिचिताः बहवः संस्कृतक्षेत्रे सन्ति तेषु सर्वेषु एषा दृष्टिः आनेतव्या तदर्थं निरन्तरसंवादः क्रियतां तान् सर्वान् प्रबोधयामः वयं कर्तव्यं किं करणीयम् इति सर्वेभ्यः किञ्चित् विषन् दातुं प्रयत्नं कुर्मः तृतीयं संस्कृतव्यवहारस्य अधिकाधिकप्रयोगः यथा भवेत् सर्वत्र तत्र तदर्थं प्रयत्नं कर्तुं शक्नुमः इदानीं न केवलं विद्यालयीय इदानीं संख्या अथवा गुणः क्वालिटी और क्वांटिटी इदानीं नेक्स्ट 10-20 इयर्स यद्यपि क्वांटिटी अपि इक्वली इम्पार्टेंट फॉर द वेरी एक्सिस्टेंस ऑफ संस्कृत डिपार्टमेंट अहम् अंगीकरोमि परन्तु क्वांटि नॉट एट द कॉस्ट ऑफ क्वालिटी इदानीं नेक्स्ट 10 इयर्स 20 इयर्स अस्माकं फोकस क्वांटिटी मध्ये न क्वालिटी मध्ये भवेत् इति सो एतादृश एवम् अन्येपि विषयाः सन्ति एतादृशविषयाः द एंटायर संस्कृत प्रोफेसर कम्युनिटी टीचिंग कम्युनिटी मध्ये आगच्छेत् तदर्थं यूस् युवर् तत्र यत् अस्ति या शक्ति अस्ति सा सर्वा शक्तिः तदर्थं व्ययीक्रियताम् पुनश्च संस्कृतेन नवसामग्री निर्माणं करणीयम् इदानीं किम् अभवत् लास्ट 150 इयर्स संस्कृतात् अन्य भाषासु अनुवादः अभवत् संस्कृत नॉलेज अन्य भाषासु गता तेन अन्य भाषा लिटरेचर समृद्धम् अभवत् संस्कृतं समृद्धम् अभवत् वा न अन्य भाषा साहित्यं समृद्धम् अभवत् संस्कृतं न जनाः अद्यापि अनुवादं पठन्ति न तु संस्कृतं गीतायाः अनुवादं पठन्ति न तु गीतां जनैः वेदांत प्रचारः क्रियते वेदान्तस्य भाषा परित्यक्ता वेद प्रचारः क्रियते वेदस्य भाषा प्रचारः न क्रियते भगवद्गीता प्रचारः भवति गीता ज्ञानयज्ञं सर्वत्र भवति परन्तु गीतायाः भाषा परित्यक्ता योग प्रचारः योगस्य भाषा परित्यक्ता आयुर्वेद प्रचारः भवति आयुर्वेदस्य भाषा परित्यक्ता तर्हि इदानीं भाषा विषये अवधानं करणीयम् इति एकः विषयः ओके 150 इयर्स संस्कृत ग्रन्थानाम् इंग्लिश अनुवादेन एक अवेयरनेस आगतं पर्याप्तम् इदानीं संस्कृतस्य एतत् करोतु अपि च संस्कृतं एन्रिच् करणीयम् इदानीं संस्कृत विज्ञान विषये उदाहरणार्थं रिसर्च करणीयं चेत् वैज्ञानिकाः संस्कृतं न जानन्ति संस्कृतज्ञाः विज्ञानं न जानन्ति इति समस्या अस्ति किल तर्हि मध्ये इदानीं ब्रिड्जिंग आवश्यकं खलु इदानीं बहु गैप अस्ति ब्रिड्जिंग कृते किं करणीयं तर्हि अन्य भाषासु ये ग्रन्थाः सन्ति ऑन डिफरेंट ब्रांचेस ऑफ नॉलेज अन्य भाषासु यत् विपुल ज्ञान भण्डारम् अस्ति तत् सर्वं संस्कृते अपि आगच्छेत् तेषां सर्वेषां संस्कृत अनुवादं कुर्मः इदानीं 150 इयर्स संस्कृततः अन्य भाषा आसीत् इदानीं विरुद्धदिशि किञ्चित् भवतु नेक्स्ट 50 इयर्स अन्य भाषातः संस्कृतं प्रति आनयामः तदा संस्कृतं समृद्धं भवति सो एतादृश कार्याणि अस्माभिः स्वीकरणीयानि आइडेंटिफै करोति चेत् एतादृशानि बहु कार्याणि सन्ति यानि संस्कृतज्ञैः एव करणीयानि तदस्माभिः करणीयम् अन्य प्रश्नः मया श्रुतं यत् भारते एव वारं वारं कोऽपि वदति संस्कृतं भारतस्य आत्मा इति परन्तु तत् कथं त्यजति इति एषा स्थितिः कथं प्राप्नोति तत् वाक्यं सत्यम्
तदेव आत्मविस्मृतिः जाता, अतः आत्म इदानीम् एवं ह्रासे अस्ति। तत्र यदि स्मारणं करोति तदा भवति। तत् कथं करणीयम् इति प्रश्नः। इदानीं ये प्रयत्नं कुर्वन्तः सन्ति, ततः पूर्वं लास्ट् 150 इयर्स् बहुजनाः संस्कृतभारती प्रथमं न, संस्कृतभारती यत् करोति एतदपेक्षया अपि 1000 टाइम्स् अधिककार्याणि अन्ये कुर्वन्तः सन्ति। all religious missionaries, social, educational, cultural institutions, ते सर्वे संस्कृतार्थं कुर्वन्तः सन्ति, न इति न। महोदयः इदानीम् अत्र संस्कृतसम्मेलनं प्रचलति 10 वर्षेभ्यः, एतदपि एक मौनतपस्या। एतादृशाः बहवः, इदानीं वर्ल्ड् संस्कृत कान्फरेन्स् अहं जानामि, रुक्मिणी महोदया सा संस्कृतनिष्ठा, संस्कृतविषये सा अधिकम् एतत् करोति कम्पेर्ड् टु अदर्स्, सो सापि एक तपस्या। सो एवं बहुजनाः कुर्वन्तः सन्ति, परन्तु अपेक्षितपरिणामः न साधितः। किमर्थम् इति पश्यति चेत् सर्वे अपि दे हेव् ट्रैड्, दे प्रयत्नम् एवं कृत, संस्कृतं इंग्लिश माध्यमेन दातुं प्रयत्नं कृतवन्तः, संस्कृतं हिंदी माध्यमेन आर्यसमाजद्वारा किं न्यूनप्रयत्नः वा अथवा अन्यान्य गुरुकुलानां द्वारा बहु संस्कृतम् अन्यभाषा माध्यमेन यच्छन्तः सन्ति, अतः सफलं न अभवत्। संस्कृतभारती इदानीम् एतावत् सर्वं प्रसरत् अस्ति। किमर्थं? संस्कृतं संस्कृतमाध्यमेन। इंग्लिश किमर्थं? विश्वे यां कामपि भाषां स्वीकरोतु, इंग्लिश हिंदी माध्यमेन नास्ति, इंग्लिश माध्यमेन, फ्रेंच माध्यमेन, स्पेनिश माध्यमेन, संस्कृतं संस्कृत माध्यमेन ददातु। मेजर अस्माकं एतद् किं पैराडैम शिफ्ट भवेत् अस्माकम् एतन्मध्ये। कथं संस्कृतस्य उज्जीवनं करणीयम्, आत्मजागृतिः कथं करणीया। यदि भगवद्गीताम् इंग्लिश माध्यमेन ददाति, in another 200 years जनाः इंग्लिश माध्यमेन एव एतत् पठेयुः, they will all secondary source एव एतत् कुर्युः, primary source access कर्तुं न शक्नुयुः, डिपेंड न भवेत्। सो संस्कृत माध्यमेन गीतां ददातु, संस्कृत माध्यमेन आयुर्वेदं ददातु। आयुर्वेद शास्त्र गत 100 वर्षे विकासः न अभवत्। किमर्थम्? आयुर्वेदस्य भाषया तस्य चिन्तनम् अध्ययनं न प्रचलति। योग शास्त्रस्य विकासः न जातः, वेदांत शास्त्रस्य विकासः न जातः। किमर्थं? तया तत्रत्य भाषया न क्रियमाणमस्ति। अतः इदानीं भारतस्य कांटेक्स्ट मध्ये अहं वदामि, हिमाचले अथवा कर्नाटकस्य कोडगु जिल्ला मध्ये अथवा नागपुर, तत्र ऑरेंज नारंगफलम् उत्तमं फलति। नागपुर विदर्भ प्रदेशे, महाराष्ट्रस्य विदर्भ प्रदेशे नारंगफलम् उत्तमं भवति। ततः यदि भवान् जयपुरे राजस्थाने नारंग कृषिं करोति चेत् फलं न प्राप्नोति। तथा अभवत् एतत्। आत्मजागरणाय अपि अहं सर्वदा वदामि उदाहरणं, लाइट भिन्न भिन्न स्विच ऑन कृत्वा प्रयत्नं करोति दीपं ज्वलति वा इति। सर्व पिञ्जं नोदयति दीपं ज्वालयितुं, कोऽपि दीपः न ज्वलति। किमर्थम् इत्युक्ते संस्कृतं नाम मेन स्विच तत्र ऑफ अस्ति, तत् चालयतु, सर्वे दीपाः ज्वलन्ति। आत्मजागरणाय अयमेव विषयः। धार्मिक क्षेत्रे किं करणीयं संस्कृतार्थं? सर्वक्षेत्रेषु इदानीम् एकमेव एतत् करणीयम् अस्माभिः। संस्कृतं व्यवहारे आनेतव्यम्, एकं सरलसंस्कृतं व्यवहारे आनेतव्यम्। सरलसंस्कृतं तत्रापि सरलीकृतसंस्कृतं न, द्वयोर्मध्ये भेदः अस्ति। सरलीकरणं नाम नियमपरिवर्तनं, नूतननियम आनयनम् इत्यादि इत्यादि, विद्यमानस्य त्यागः। केचन वदन्ति द्विवचनं त्यज्यतु, एतद् मास्तु इत्यादि, सरलीकरणं करणीय न, वी आर् नाट् फार् देट्। पाणिनीय संस्कृतं, परन्तु तत्रैव सरलमुखम् अस्ति, तद्वारा एतत् करोतु इति, तावदेव। इदानीम् उदाहरणार्थम् अहं वदामि, भवान् इदानीम् अत्र मन्दिरे अस्ति, उदाहरणार्थं वदामि, भवान् यः भक्तः आगच्छति, भक्तेन सह तु द्वित्राणि वाक्यानि तु वदत्येव, संवादं करोति। द्वित्राणि वाक्यानि हिंदी भाषया इंग्लिश भाषया वदतु, पुनः अतिरिक्तरूपेण एकं द्वयं संस्कृतवाक्यमपि वदतु।
यत् वदति तत् संस्कृतेनापि वदतु, नष्टं किमपि नास्ति। भवतः किञ्चित् एनर्जि, भवतः किञ्चित् केलरी बर्न् भवति, भवतु उत्तमं, भवतः अपि लाभः, प्रचारः भवति, तावदेव। न्यूनातिन्यूनम् ओ संस्कृतमिति एका भाषा अस्ति इति स वक्तुं शक्यते इत्यपि जानाति, नो चेत् केवलं पूजायाम् इति, यतः संस्कृतं मीन्स् इति तस्य भावना भवति, परिवर्तयेत्, कर्तुं शक्यते। कक्ष्याम् अपि चालयितुं शक्यते, बहु किमपि एतादृश सरलकक्ष्याः चालयितुं शक्यते। भारतीयान् सर्वान् अन्यान् सर्वान् संस्कृतं पाठयामः। एतत् परिवर्तनं न क्रियते शीघ्रं, तर्हि पूजायां संस्कृतस्य प्रयोगः यदि इदानीं विद्यमानां स्थितिमपि तत् परिवर्तयति। इदानीम् आल्रेडि बहुत्र रीजनल् लाङ्ग्वेज् मूव्मेण्ट्स् मध्ये प्रचलति, तत्रापि संस्कृतं गतं। पूर्वं सर्वं तत्र एतद् भवति स्म, अर्चना इदानीं प्रादेशिकभाषायां भवति। प्रादेशिकभाषायां भवतु न इति अहं न वदामि, परन्तु संस्कृतं न त्यजतु। विशेषतया अमेरिकादेशे कुलश्रेण्याम् अग्रे ये केपि आगच्छन्ति तेषां तत् परिचयः अपरं च अस्मिन् विषये सम्बन्धः अधिकः नास्ति इति पुरातनकालीयाः एव ते एवं वदन्ति, किमर्थम् इदानीं संस्कृतेन उत्तरार्चना। अस्माभिः सम्यक्, अस्माभिः अग्रिम 20 years 50 years द्रष्टव्यम्। अग्रिम एतदर्थम् इदानीं सज्जतां कुर्मः। 2030 मध्ये, 2040 मध्ये, 2050 मध्ये जगत् कथं स्यात्, तदर्थं संस्कृतज्ञैः अस्माभिः का सज्जता करणीया। यदि इदानीं वयम् अग्रिमसमयार्थं प्लानिङ्ग् कुर्मः, तस्मिन् समये संस्कृतं विफलं न भवेत्। तत् एकः विषयः। एतादृश विषन् डिस्कशन् अपि अपेक्षितं संस्कृतज्ञानां मध्ये, भिन्नभिन्न फोरम्स् मध्ये, एकः विषयः। द्वितीयं तत्र बालानाम् एतद्विषये अग्रिमसन्तति विषये अपि अस्माभिः बहु चिन्तनं करणीयं। संस्कृतेन सम्भाषणम्, अन्यत् किमपि न। इदानीम् उदाहरणार्थं उदाहरणं वदामि, मम सदृशगृहाणि बहूनि सन्ति। मम पुत्रः इदानीम् 8ම कक्षायां पठति, 13 वर्षीयः। जन्मतः अद्यपर्यन्तम् अहं, मम पत्नी च मम पुत्रेण सह कदापि संस्कृतं विहाय अन्यभाषा शब्दम् एकमपि न उक्तवन्तः। तस्य संस्कृतभाषायां धाराप्रवाह नाम मातृभाषा तस्य, तदतिरिच्य प्रयत्नेन विना सः अन्य 4 भाषाः जानाति। इंग्लिश जानाति, हिंदी जानाति, मराठी जानाति, कन्नड जानाति। संस्कृतज्ञानेन अन्यभाषा चतुष्टयम् अधिकं। बहवः उक्तवन्तः तस्य तद् इंग्लिश हिंदी माध्यम एतद् विद्यालये हिंदी अपि अस्ति, इंग्लिश अस्ति। भवान् गृहे हिंदी यदा आरम्भकक्षासु शिक्षिका क्लास् रूम् मध्ये क्लास् टीचर् भवति किल, वारं वारम् आहूय अस्मान् उक्तवन्तः, भवद्भिः गृहे बालेन सह इंग्लिश सम्भाषणं करणीयं, हिंदी सम्भाषणं करणीयम् इत्यादि, नो चेत् सः पृष्ठतः भवति। वयं चिन्तामेव न कृतवान्, न इति। सः कक्षायां प्रथमः अस्ति। आरम्भे किञ्चित् विलम्बः, अनन्तरं सर्वविषयेषु। अतः भवान् यदि पुत्रविषये च अहम् अन्यदपि वदामि, भवन्तः अन्यथा मा चिन्तयन्तु। अत्रत्य इदानीम् अत्र अहं संस्कृतभारती अमेरिका मध्ये अपि संस्कृतभारतीजनैः सर्वैः सह वदन् अस्मि। मम अवलोकनानुसारम् अन्यथा मा चिन्तयन्तु कोऽपि, अधिकांशभारतीयाः अत्र स्वपुत्राणां कृते बहु अन्यायं कुर्वन्तः सन्ति। अस्माकं बालान् वयमेव अस्माकं परम्परातः कट् आफ् कुर्वन्तः स्मः। जस्ट् वी आर् किल्लिङ्ग् अवर् स्टूडेण्ट्स्, अपत्यानि पुत्रपुत्रीं वयमेव मारयन्तः स्मः। किमर्थम् इत्युक्ते वयम् अस्माकं मातृभाषायां न वदामः। वयं चिन्तयामः तेन सह इंग्लिश् न भाषते चेत् सः विद्यालये पृष्ठतः भवति। अस्माकम् अज्ञानं। यदि मल्टीलिङ्ग्वल् बालः भवति तस्य IQ अधिकं भवति, मोनोलिङ्ग्वल् बालः भवति तर्हि तस्य IQ न्यूनं भवति, सामर्थ्यम् अधिकं भवति। पितरः वदन्ति विद्यालये प्रातःकाल सायं पर्यन्तं सः आङ्ग्लमाध्यमे भवति, अतः गृहे अपि सः आङ्ग्लं वदति। न, यू एलो हिम् टु स्पीक् इंग्लिश्, अतः तथा भवति। भवान् यदि स्ट्रिक्ट् अस्ति, गृहे आङ्ग्लभाषा नास्ति,
केवलं मातृभाषा। संस्कृतम् इत्यपि अहं न वदामि, भारतीयभाषया वदतु। पश्यतु, 100% सः एतद् भवति, मातृभाषया सह सम्बद्धः भवति। धैर्यं करोतु, तावदेव सः विश्वनायकः भवेत्। तथा तं वर्धयितुं शक्यते। विद्यालये किमपि एतत् न भवति, न्यूनता न भवति। यदि न्यूनताम् अनुभवति, वयं कथं, भवान् बाल्यकाले इंग्लिश् भाषया वर्धितः किं? भवान् तमिळ् माध्यमेन पठितवान् स्यात्, कथं भवान् अत्र सफलः अस्ति? वयमेव प्रमाणम्। अस्तु, अन्य प्रश्नः भवतु, समीचीनम्। मने दशकला मितः विरामः गीतं दशकला सप्रत्यागन्तव्यं। तस्य रुक्मिणीपरिचय पूर्वं निवेदयामि यत् कार्यक्रमे किञ्चित् परिवर्तनं सञ्जायते। यानि गीतानि द्वितीयसत्रान्तरे रक्षितानि आसन्, तर्हि तानि गीतानि श्री पंडित धर्मपालः अस्मिन् सत्रान्तरे गासन्। श्री परिचय रूपेण किञ्चित् वक्तव्यं भवति। रुक्मिणी महाभागा तत्र विषये एका विशेषता अस्ति यत् विश्वे द्वे संस्कृतविद्यापीठे इति चेत् एका सौत् अफ्रीका, एकं साउथ अफ्रीका मध्ये आसीत्, अपरा अत्र। तर्हि विश्वे सा एका संस्कृतज्ञा अस्ति यया उभे पदे अलोक्यते, उभे पीठे अलोक्यते। तर्हि तत् वचनपूर्वकं तत् भवतीं निवेदयामि यत् अस्मान् स्वकीयेन लेखेन सम्भावयतु। धन्यवादः अरविन्दमहाभागाः। भवतः भाषणानन्तरम् एतत्तु शास्त्रीयविषयं कृत्य इयं मम प्रथमप्रयासः वर्तते। शास्त्रीयसंस्कृतविषयं संस्कृतभाषया एव कर्तव्यमिति। विषयस्य शीर्षकः अस्ति पातञ्जलयोगसूत्रे ऋतम्भराप्रज्ञायाः स्वरूपम्। योगसूत्रस्य समाधिपादे 48 सूत्रे पतञ्जलमुनिना प्रज्ञायाः परिभाषा कथितं ऋतम्भरा तत्र प्रज्ञा इति। सहैव तत्पादे 17सूत्रे सम्प्रज्ञातसमाधेः प्रकाराः 4 प्रकटिताः। वितर्क विचार आनन्दास्मितानुगता अस्मितानुरूपानुगमात् सम्प्रज्ञातः इति। 4 प्रकारेषु च विचारानुगतसमाधिरेखा वर्तते। वितर्कस्य तथा विचारस्य च प्रत्येकं द्विधा विभज्य सूत्रितम् अग्रे 240, 340 तथा 440 सूत्रेषु तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः, स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का, एतयैव सविचारा निर्विचारा च व्याख्याता इति। प्रत्येकसम्प्रज्ञातसमाधेः चरमावस्थायां प्रज्ञा उदेति च इति वयम् अवगच्छामः। किञ्च निर्विचारसमाध्यवस्थायां या प्रज्ञा आविर्भवति सा सर्वप्रज्ञासु श्रेष्ठा सैव ऋतम्भरा प्रज्ञा इति संकेतश्च लभते 47 सूत्रे निर्विचारवैशारद्ये अध्यात्मप्रसादः इति। अत्र प्रश्नोऽयम् आयाति किं प्रत्येकसमाध्यवस्थायां या प्रज्ञा उदेति ताः सर्वाः एकैव रूपा वर्तन्ते अथवा तासु प्रज्ञासु न्यूनाधिकभेदेन वर्तन्ते इति। निर्विचारसमाधिप्रज्ञायाः उत्कृष्टस्थानकथनेनैव
प्रश्नोऽयं सम्भवति। तस्य प्रश्नस्यैव प्रतिरूपं भवति यदि न्यूनाधिकभेदाः स्वीकरवाम तर्हि किं प्रज्ञा एका अथवा अनेका इति। प्रश्नद्वयस्योत्तरान्वेषणमेव अस्य लेखनस्योद्देशः। अस्मिन् सन्दर्भे प्रथममेव स्मर्तव्यं यत् योगसूत्रे प्रज्ञा इति शब्दस्य सन्ति अनेके पर्यायाः, यथा अन्यताख्यातिः, प्रसादः, प्रसङ्ख्यानः, सम्प्रज्ञातसमाधिः, समापत्तिः, धर्ममेघसमाधिश्च। प्रथमपादस्य द्वितीयसूत्रव्याख्याने व्यासमहर्षिभिर्प्रज्ञायाः परिभाषा दत्ता। कथयन्ति तत्र यदा त्रिगुणात्मिकबुद्धौ रजोगुणतमोगुणानाम् अभावः सञ्जायते तदा परं प्रसङ्ख्यानम् इत्याचक्षते ध्यायिनः इति। अत्र सन्देहोऽयं भवितुमर्हति, यदि त्रिगुणात्मिका बुद्धिरस्ति तर्हि रजोगुणतमोगुणानाम् अभावः कथं नु भवेत् इति। योगमतानुसारं रजोगुणतमोगुणानां नैव अशेषोन्मूलनं भवति, परं तेषां सत्वगुणेन समग्राभिभवः सम्भवति। साधनपादे द्वितीयसूत्रे सत्वगुणवर्धनेन क्लेशानां तनूकरणं भवतीति तथ्यस्यैव प्रमाणं लभते। समाधिभावनार्थः क्लेशतनूकरणार्थश्च इति। अतः सत्वगुणस्य बाहुल्यात् अथवा सत्वगुणेन अभिभवात् रजोगुणतमोगुणानां प्रायः अनुपस्थितिरेव प्रज्ञावस्था। सा प्रज्ञा या समाधिः सत्वबुद्धौ एव उदेतीति योगशास्त्रस्य सिद्धान्तः। सम्प्रज्ञातसमाधिर्न केवलैका परं चतुर्विधा इति सप्तदशमसूत्रकथनेन जिज्ञासा भवति, किं चतसृषु समाधिषु याः प्रज्ञाः भवन्ति तासां प्रत्येकं स्वरूपम् एका अनेका वा इति। अस्य समाधानं प्राप्नोति यत् चतसृषु समाधिषु प्रत्येकं प्रज्ञा तत्तत् समाधिविषयम् अनुसृत्यैव भवति लभते। चतसृषु समाधिषु आलम्बनविषयोऽस्ति पृथक्, अतैव प्रज्ञापि विषयसीमाम् अनुसरतीति अवगम्यते। आलम्बनविषयम् अधिकृत्य जानीम यत् वितर्कानुगतसम्प्रज्ञातसमाधौ विषयोऽस्ति कोऽपि स्थूलः। यथा पूर्वं कथितं वितर्कानुगतसम्प्रज्ञातसमाधिश्च द्विधा विभाजिता, सवितर्कनिर्वितर्कसमाधिरिति। यदा प्रज्ञायां स्थूलविषयः तर्कसहितेन विलसति सा सवितर्कप्रज्ञा इति ज्ञायते। अन्या च निर्वितर्कप्रज्ञा यत्र नास्ति कोऽपि तर्कः विषयं प्रति। अस्याम् अवस्थायां प्रज्ञा विषयेन सह एकत्वं प्राप्त्वा तिष्ठति। तथैव सवितर्कनिर्वितर्करीत्या सर्विचारनिर्विचारप्रज्ञयोः व्याख्यानम् अवगन्तव्यम् इति। अत्र केवलम् अयमेव विशेषः, विचारानुगतप्रज्ञायाः विषयः भवति कोऽपि सूक्ष्म इति। पूर्वं सप्तदशमसूत्रे एतदपि सूचितं यत् चतसृषु समाधिषु अस्मितानुगतसम्प्रज्ञातसमाधिः सर्वश्रेष्ठा इति। अधुना निर्विचारवैशारद्ये अध्यात्मप्रसादः ऋतंभरा तत्र प्रज्ञा इति कथयित्वा निर्विचारसम्प्रज्ञातसमाधिरेव सर्वोत्तमा गणिता। यदि ऋतंभरा प्रज्ञा निर्विचारसमाधौ एव आविर्भवति तर्हि आनन्दानुगत अस्मितानुगतसमाधि ययोः आलम्बनविषयश्च सूक्ष्म एव भवति, ते विचारानुगतसमाधौ एव अनुप्रवेष्टुं शक्यते। अन्यथा अस्मितानुगतसमाधेः तथा निर्विचारसमाधेश्च मिथः विरोधः भवेत्। पतञ्जलयोगसूत्रे यद्यपि समाधयः अनेकाः गणिताः, प्रज्ञापि अनेका इति सङ्केतः कदापि न लभ्यते। अतैव वाचस्पतिमिश्रविज्ञानभिक्षुप्रभृतयः भाष्यकाराः ब्रुवन्ति यत् सर्वाः प्रज्ञाः ऋतंभरा प्रज्ञा जातेः एव उदाहरणानि सन्ति इति। अतः निष्कर्षोऽयं भवति यत्
ऋतंभरा प्रज्ञा एकैव अस्ति, यद्यपि समाधयः अनेका भवेयुः आलम्बन विषयानुसारेण। तथापि आशंका उदेति, प्रज्ञाजातेः एव सर्वाः प्रज्ञाः भवन्ति चेत् निर्विचारसमाधिप्रज्ञायाः श्रेष्ठत्वं किमर्थमिति। आलम्बनविषयस्य दोषाः प्रज्ञायां भवितुं न शक्नोति। तेनैव कारणेन यदुक्तं सवितर्कसमापत्तौ या प्रज्ञा भवति सा संकीर्णा इति, तत् युक्तिसङ्गतं न वा इति अपरोऽयं प्रश्नः। प्रज्ञा एकस्याम् अवस्थायां संकीर्णा, अन्यस्याम् अवस्थायां च शुद्धा इति कथं नु भवेत्? किं गोत्वजातिः पुच्छविहीनगावौ न्यूनं प्रकाशते, तथा सर्वप्रकारेण स्वस्थगावौ पूर्णतया प्रकाशितुं शक्यते? संभवतः एतदेव मनसि कृत्वा वाचस्पतिमिश्रविज्ञानभिक्षु भाष्यकारैः भणितं 240 सूत्रस्य व्याख्याने भिक्षुणा इयं च समापत्तिः अपरं प्रत्यक्षं युक्त्यपि दत्ता अविद्यालेशसम्बन्धात् इति। वाचस्पतिमिश्रभागैरपि तत्त्ववैशारद्याम् अस्मिन् सूत्रव्याख्याने कथितं तद् अनेन योगिनः अपरं प्रत्यक्षम् उक्तम् इति। परं किं प्रज्ञाजातेः युक्तिगतरूपेण प्रकटिता व्यक्तिगतरूपेण प्रकटिता प्रज्ञा एकाम् अवस्थायाम् अपरा, अन्यस्याम् अवस्थायां च परा भवेत् इत्यस्य प्रत्युत्तरं कोऽपि भाष्यकारः न ददाति। उषर्बुद्धार्यमहाभागः सूचयति, संभवतः सवितर्कसमापत्तौ या प्रज्ञा उद्भवति सा न शुद्धा, परं शब्दो वा अर्थो वा ज्ञानं वा अहं जानामि इति मनसि मोहम् उत्पादयति आलम्बनविषयं प्रति। अपि च प्रज्ञावस्थायामपि मनः दर्शनदृश्यरूपेण विभज्य भाति इत्यपि कथयति। परम् एष तर्को अनुचितः प्रतिभाति। समाधेः परिभाषा वर्तते तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः इति। अर्थेन अथवा विषयेन सह एकात्मतैव अस्याभिप्रायः। अतः प्रज्ञावस्थायां मनसः दर्शनदृश्यरूपेण द्विधा भाजनं कर्तुं न शक्यते स्याद्। अनेन कारणेन योगसूत्रभाष्यविवरणकारः शङ्करः भगवत्पादशङ्कराचार्यात् भिन्नोऽयं कोऽपि विद्वान् शङ्करनामा ब्रवीति, सवितर्कसमापत्तौ योगिनोऽपि प्रथमतरा समापत्तिः लोकप्रत्यय अविशिष्टा इति। तस्य मतौ निर्वितर्कसमापत्तौ एव रजोगुणतमोगुणानाम् अभावः सम्भवति। अपि च वितर्कः अध्याससमानः, अतः सवितर्कः लौकिकप्रत्यक्षः एव इति तस्याभिप्रायः। पतञ्जलमहर्षिणा समाधिपादस्य 17सूत्रे वितर्कविचारानन्दास्मितानां प्रवर्धनं नैव कृतं। तथा समाधिपादस्य 41 सूत्रेपि समापत्तेः आलम्बनविषयचर्चायाम् आलम्बनविषयः त्रिधा वर्णितः। क्षीणवृत्तेः अभिजातस्यैव मणेः ग्रहीतृग्रहणग्राह्येषु तदज्जनता समापत्ति इति। एतदपि स्मर्तव्यं यत् केवलं समाधिपादस्य 2-3-24 सूत्रान् वर्जयित्वा अन्येषु सर्वस्थानेषु सम्प्रज्ञातसमाधिः चतुर्विधैव वर्णिता पतञ्जलमुनिना। संभवतः प्रथमं सम्प्रज्ञातसमाधिप्रकाराः 4 एव आसन्। कालान्तरं कस्मादपि कारणात् वितर्कविचारयोः प्रत्येकं द्विरूपं समभवत्। अतैव तेषां सन्दर्भे उद्भूतप्रश्नानां समाधानं तुष्टिजनकं न वर्तते। धन्यवादः। यदि प्रश्नाः भवेयुः। अहं चिन्तयामि यत्
तत्र निर्विचार यदा प्रयुज्यते शब्दः तर्हि यदा मनः विचारशून्यं भवति अत्र तु अयमेव प्रश्नः। न यथा सर्वेषु धर्मेषु अन्तिमायाम् अवस्थायाम् आध्यात्मिकया निर्विचारता इत्यस्य तत्र सामञ्जस्यमस्ति। तर्हि यदा निर्विचार भवति समाधि तर्हि ऋतम्भरा इति तस्मात् इति चिन्तयामि। साधु तत्र योगशास्त्रे निर्विचारात् परम् आनन्दानुगतसम्प्रज्ञातसमाधिरस्ति, तदनन्तरम् अस्मितानुगतसम्प्रज्ञातसमाधिरपि अस्ति इति कृत्वा निर्विचारस्य तत्र परिभाषा दत्ता पतञ्जलिमुनिना सूक्ष्मविषयं प्रति तर्कविहीनम् इति। एतत्तु भेदः, एष भेदः। तर्हि अयं प्रश्नः तत् गीतायामपि उद्भवति यत् न किञ्चिदपि चिन्तयेत्। गीतायामस्ति न किञ्चिदपि चिन्तयेत्। तर्हि केचित् कथयन्ति यत् न किञ्चिदपि चिन्तयेत् इति तु शून्यवादं सूचयति इति न किञ्चित् अन्यत् ईश्वरादन्यत् इति। तर्हि यदा यथार्थं निर्विचारः भवति तदा मन्ये अन्तिमा गतिः समाधि। मनः गीतायां उक्तं न इङ्गते इति, दीपः न इङ्गते इति स्थितिः अस्ति, स एव निर्विचारस्थितिः अथवा मन्ये तदेव भवितुमर्हति। परन्तु न इङ्गते इत्यत्र मनः एकत्र केन्द्रितं भवति, मनः न कम्पते, विचारः न भवति। परन्तु एकत्र केन्द्रितं भवति चेत् तस्मिन् विचारे प्रवर्तेत खलु, तन्मयत्वम् आगच्छति, तु प्रवर्तते न, एतदेव तदापि तन्मयत्वम् आगन्तुं शक्यते। तर्हि निर्विचार शब्दे एषा शङ्का सञ्जायते। विचार इति लौकिकशब्दार्थस्य एतदेव मनसि कृत्वा शास्त्रीयग्रन्थान् पठनम् आवश्यकं। शास्त्रीयदृष्ट्या निर्विचारस्तु लौकिकभाषायां यः अर्थः वर्तते तत्तु न लौकिकभाषायां बहुशः निर्गतः विचारः निर्विचारः। अत्र तु विचारस्य अत्र तत्र प्रवर्तनं निर्गतं, स्थिरम् एकाग्रता तत्र प्राप्ता इति कृत्वा अवधानं तत्रैव विषयेण सह एकत्वं तत्र आगतं। स्थितप्रज्ञता अपि स एव, स्थितप्रज्ञतापि जीवन्मुक्ति इति तत्र स्थितप्रज्ञया भवेत्। अत्र तु योग स्थितप्रज्ञता मन्ये अन्यः विषयः सञ्जायते। अन्यविषयः शङ्कराचार्यस्य मतानुसारेण तदपि जीवन्मुक्तेः अवस्था एव इति तेषां कथनं कुत्र तत्र गीताभाषायामेव भाष्यते। जीवन्मुक्तस्य शङ्करभाष्येषु जीवन्मुक्ति इति शब्दः केवलं जीवन्मुक्तस्य मनःप्रसादत्वम् एतच्च समानं। मन अध्यात्मप्रसादः तत्र यौगिकशब्दः वर्तते। प्रज्ञा रत्नपरा प्रज्ञा इति नाम वर्तते, तर्हि प्रज्ञायाः काचित् संज्ञा, तत्र रत्नपरा इति संज्ञा वा अथवा तत्र अर्थपूर्णं नाम तत् द्वयमेव। संख्या परिभाषा तु वर्तते एव, तत् सा स्थितेः तस्याः स्थितेः नाम ऋतम् इति। पर ऋतं बिभर्ति इति ऋतम्भरा
इति तस्य अर्थमपि तत्र मिलति एव। पतञ्जलि व्यासभाष्य कथितं तत्रैव ऋतमिति सत्यं। ऋतं बिभर्ति इति सत्यमिति ऋतं तत्र वैदिकवाङ्मये ऋत इति प्रथममेव दार्शनिकशास्त्रे योगशास्त्रे एव ऋतमिति शब्दस्य प्रयोगः वर्तते। सत्यं शब्दस्य वेदं च सत्यं च सत्यं च भेदः वर्तते। भेदः वर्तते तत्र ऋतं सर्वव्यापकं वर्तते। सत्यं मया श्रुतं यत् ऋतम् इत्युक्ते वर्ड् फार् वर्ड् तथैव सत्यम् इत्युक्ते जस्ट् तथा भवति, इत्युक्ते सारांशः समानः भवति, तत्र सत्यं भवति, परन्तु भेदः भवितुम् अर्हति। अनुवादे कठिनाः अनुभवेयुः। एकस्यां भाषायां ये शब्दाः वर्तन्ते तस्य अनुवादं यदि यथा संस्कृतभाषायां जस्टिस् सत्यं यदि महात्मा गान्धिना सत्याग्रह शब्दः प्रयुक्तः तत् महत्वपूर्णः। आयुर्वेदे हितभुक् मितभुक् ऋतभुक् इत्यस्ति। तत्र ऋतभुक् इत्यस्य अत्र ऋतंभरा इत्यस्य उभयत्र ऋतभुक् इति किम्? ऋतभुक् हितभुक् मितभुक् ऋतभुक् एते मितभुक् तु स्पष्टमस्ति। ते सुखिनः भवन्ति इति यदि आहार तन्मध्ये सन्दर्भे तत्र कथ्यते। हितभुक् मितभुक् ऋतभुक्। चरकसंहितायां ऋतंभरा प्रज्ञा तु सम्प्रज्ञातसमाधिमध्ये एव भवति इति अस्ति खलु। ऋतंभरा प्रज्ञा सम्प्रज्ञातसमाधेः समाधौ भवति। अन्य समाधिसन्दर्भे प्रज्ञा भवति। अयमेव प्रश्नः मया तत्र प्रश्नः पृष्टः तत्र ऋतंभरा प्रज्ञा अन्य प्रज्ञा मध्ये भेदः नास्ति। भेदः न भवितुम् अर्हति। यदि प्रज्ञा एकावस्था एव तदा भेदः न भवितुम् तदेव प्रश्नः, अयमेव प्रश्नः तत्र उदेति इति लेखनस्य उद्देशः। तस्य प्रत्युत्तरं न मिलति पतञ्जलि योगसूत्रे अथवा भाष्ये वाचस्पति भिक्षु मध्ये भी न मिलति। एकः सामान्यप्रश्नः मम मनसि उत्पन्नः। प्रज्ञा इति एतद् परिशुद्धा एव किल? परिशुद्धा प्रज्ञा इति तत्र पुनः अन्तिमरूपमेव प्रज्ञा। प्रायः जीवन्मुक्तावस्था। पुनः ऋतंभरा इत्यस्य विशेषणस्य आवश्यकता। सम्प्रज्ञातसमाधिः सबीजा भवति, सबीजसमाधिः। तत्र विषयम् अधिकृत्य धारणा ध्यान समाधिः प्रवर्तते। तो तदवस्थायां विषयेन सार्धम् एकात्मता भवति इति कृत्वा विषयस्य ऋतंभरा ऋत इति विषयस्य सत्यं तत्र प्रतिभाति। महामेघ समाधिरपि महामेघ धर्ममेघ सूत्र बौद्ध धर्ममेघ अपि शब्दः बौद्धदर्शने एव भवति। योगशास्त्रे वर्तते। तदनन्तरं दार्शनिके हिन्दू दार्शनिके 6 दर्शनेषु न मिलति। बौद्धधर्मे एव बौद्धदर्शने धर्ममेघस्य समाधेयस्य सम्बन्धः अवश्यं वर्तते। तत्र निर्विचारसमाधिः अन्तिमचरमावस्थायां यदा प्राप्नोति तस्यावस्थायाः
नाम वर्तते धर्ममेघसमाधिः इति। तस्याम् अवस्थायाम् एव ऋतम्भरा प्रज्ञा उदेति। एवं केवलं विनोदेन एकं प्रसङ्गम् उल्लिखामि। घृतं शुद्धमेव, परन्तु शुद्धघृतं लभ्यते इति आपणेषु बोर्ड् फलकं भवति, शुद्धघृतं लभ्यते। किमर्थं घृतसदृशम् अन्यत् वनस्पति डाल्डा यदा आगतं तदा अस्य प्रयोगस्य प्रारम्भः अभवत्, ततः पूर्वं नासीत्। एवम् इतरभिन्नम् इति दर्शयितुं शुद्धघृतम् इति शुद्धशब्दविशेषणम् यदा समाधि आभासः सञ्जायते अन्यः कोऽपि प्रश्नः? समाधयः अपि बहुविधाः सन्ति। प्रथमकल्पः अनुभवाम्य वयं सर्वे अनुभवामः समाध्यवस्थाः बहवः सन्ति। प्रारम्भावस्थायां, तदनन्तरं निर्विकल्प, सर्वेषामपि अनुभवेपि तद् अनुभवितुं शक्यते। ध्यानावस्थायां ध्यानावस्थायां धारणा ध्यान समाधि, सो धारणा यदा प्रारभ्यते हम सर्वदा शुद्धः न भवति। किञ्चित् न्यूनता तत्र अनुभवितुं शक्यते।